हरि ओं नमस्कारः। आरो सूर्य श्रोतॄणां सर्वेषां स्वागतम्। निर्विघ्नम् एतावता वयं संस्कृतमाध्यमेन श्री अरविन्दस्य साधनचरितम् इति यत्किञ्चित् अत्यन्त संग्रहरूपेण ज्ञातवन्तः। अत्र तस्य शीर्षिका आसीत् युगपुरुषः। तत्र युगस्य कर्ता इति वा युगस्य निर्माता इति वा प्रायः किमपि स्वीकर्तुं शक्यते। तत्र अधिकं तु तस्य आध्यात्मिकजीवनं वयं न स्पृष्टवन्तः, यतः तद्विषये पृथक् पूर्वं तेलुगु भाषया विषयाणां प्रस्तावनम् आसीत्। केवलं तस्य बाल्यं, तस्य व्यवहारः, तदानीन्तनवातावरणं, तस्मिन् वातावरणे तस्य श्री अरविन्दस्य जीवनविधिः, आलोचना सरलिः अपि कथम् आसीत् इति ज्ञातवन्तः। सामान्यतया वयं तस्य बहिस्तः यत् दृश्यते तदेव वयं ज्ञातुं शक्तवन्तः। वस्तुतः श्री अरविन्दः एव तद् उक्तवान् इति, मम जीवनचरितम् इव, इत्युक्ते बयोग्रफी केपि लेखितुं न शक्नुवन्ति इति। किमर्थं तथा उक्तवान् इत्युक्ते, बहिस्तः यत् दृश्यते बाह्यजीवनमेव न, अत्यन्त प्रामुख्यं तस्य श्री अरविन्दस्य अन्तरङ्गम्, अन्तर्मुखम्, आन्तरङ्गिकजीवनम्। अन्तः तस्य विचारः कः, तस्य उद्देशः कः, कियत् पर्यन्तं सः गतवान्, किं सः दृष्टवान्, दृष्ट्वा अस्मान् किं प्रकटितवान् इति विषये एव अधिकम् अवधानं करणीयम्। अतः तथापि बहवः प्रयत्नं कृतवन्तः। वस्तुतः श्रीनिवास अय्यङ्गार् महोदयः इति तत्र आन्ध्र यूनिवर्सिटी वैस् चान्सलर् आसीत्। तस्य लेखनं प्रायः श्रीमाता अपि आमोदितवती इति आङ्ग्लभाषया। प्रायः इतोपि द्वित्राः अपि लिखितवन्तः इति अहं श्रुतवती। मम भाग्यम् अत्यन्त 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 अल्पं स्वल्पं भागम् अहमपि किञ्चित् ज्ञातवती। एतस्य मूलं पुस्तकमस्ति सम्भवामि युगे युगे इति, कोङ्गरभास्करराय महोदयेन लिखितं नाटकं, दृश्यकाव्यम् इति। तस्य एव अहं युगपुरुषः इति शीर्षिकां कृत्वा संस्कृतमाध्यमेन अनुवादं कृतवती। एतत् पुस्तकं तु तत्र बहुत्र लभ्यते, किन्तु नूतनतया इतोपि मुद्रणं करणीयमपि अस्ति। तत्र भाषाविषये किञ्चित् परिशीलनमपि कृत्वा पुनर्मुद्रणं तु भविष्यति, यदा भवति तदा सूचयामः। उद्देशस्तावत् सरलया भाषया अपि यदि वदामः तर्हि तत्र न केवलं तेलुगुजनाः, तेलुगु इतरजनाः अपि एतं विषयं जानन्तु इति प्रयत्नः आसीत्। ततः दोर्बल प्रभाकर शर्मा महोदयस्य, मम आचार्याः बाल्यादपि, तेषां परिष्करणं, तेषाम् आध्वर्यवे एतस्य अनुवादः अपि सञ्जातः। पुनः परिशीलनेनापि तत्र संस्कृतभारती शिक्षक प्रमुखः डॉक्टर HR विश्वास महोदयः इति, तत्र सः महोदयः अपि एकवारं परिशीलनमपि एतत् पुस्तकं परिष्कृतवान् किञ्चित्। एतदहं वक्तुम् इच्छामि। मम भाग्यम्
अहं संस्कृतेन वक्तुं शक्तवती, सर्वे स्वीकृतवन्तः इति मम आनन्दः। अग्रे एतस्यैव अन्यत् पुस्तकमेकं स्वीकरणीयम् इति, तत् तेलुगु संस्कृतम् इति भाषाद्वयेपि करणीयमिति विचारः अस्ति। तत् किम् इति अग्रे सूचयामः। एतत् जीवनं सर्वं केवलं तेलुगु भाषया अपि भवतु इति निरीक्षणमस्ति। वस्तुतः एतत् सरला एव भाषा आसीत् किल इति चिन्तितम्। यदि शक्यते तस्यापि परिशीलनं कुर्मः। एतद्विना वयम् अन्यदपि विष्णुसहस्रनामम् अपि प्रचलदस्ति। तत् प्रायः अन्यस्मिन् दिने गुरुवासरे कदाचित् तदपि प्रचलदस्ति। तत्रापि सर्वे श्लोकाः न सन्ति। यावत् शक्यते तावत् तस्यापि ध्वनिमुद्रणं भवन्तः श्रोतुं शक्नुवन्ति। एवं जयतु जयतु भारतं, जयतु जयतु संस्कृतम्। ॐ नमो भगवते, सर्वेभ्यः नमः, सर्वेषां धन्यवादाः। पुनः नूतन विषयेन वयं पुनः मिलामः, पुनः आगच्छामि। धन्यवादः।